जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्याः रुद्रावसवः सर्वाणि च चन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे व्रणीयन्ते वोमतनित्यो नारायणः ब्रह्मा नारायणः शिवस्य नारायणः शक्रस्य नारायणः ध्यावा पृथिव्यो च नारायणः कालस्य नारायणः दिशस्य नारायणः ऊर्ध्वस्य नारायणः अतस्य नारायणः अन्तर्बहिश्च नारायणः नारायणाय वेदकम् सर्वम् यद्भूतम् यस्य भव्यम् निष्कलङ्को निरञ्जनो निर्वकल्पो निराख्यातशुद्धदेव एको नारायणः न द्वितीयोऽस्य कश्चिदिय एवम् वेद स विष्णुरेव भवति ओमिच्छग्रे व्याहरेतु नम इति पश्यातु नारायणायेत्युपरिष्ठातु ओमिच्छेकाक्षरम् नम इति ध्येयक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणास्याष्टाक्षरम् पदम् यो हा वै नारायणास्याष्टाक्षरम् पदमध्येति अनपब्रवः सर्वमायुरेति विन्दते प्राजापत्यम् रायस्पूषम् गौपत्यम् ततोऽमृतत्वमश्नुते य एवम् वेद प्रत्यगानन्दम् ब्रह्मपुरुषम् प्रणवस्वरूपम् अकारमुकारमकार इति तानेकता समवर्तते ततोमिति यमुक्त्यामुच्यते योगी जन्म संसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकम् गमिष्यति तदिदम् ब्रह्मपुण्डरीकम् विज्ञानघनम् तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनम् सर्वभूतस्तमेकम् नारायणम् कारणरूपमकार परब्रह्मोम् एतादद्रवसरो योतीति प्रातरदीयानो रात्रिकृतम् पापम् नाशयति सायमदीयानो दिवसकृतम् पापम् नाशयति माध्यन्ति समादिच्छा विमुखोतीयानः पञ्चपादकुपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यम् लभते नारायणासायुज्यमवाप्नोति नारायणासायुज्यमवाप्नोति य एवम् वेद इत्युपनिषत् श्रीयकान्ताय कल्याण